निर्गच्छाश्वं महाभाग सङ्गृह्य पुरुषर्षभ यज्ञं पैतामहं वीर निर्वर्तयितुम् अर्हसि सुपर्णवचनं श्रुत्वा सों शुमान् अतिवीर्यवान् त्वरितं हयमादाय पुनरायान्महातपाः ततो राजान मा साध्य दीक्षितं रघुनन्दन न्यावेदयत् यथा सुपर्ण वचनं तथा तच्छ्रुत्वा घोरसङ्काशं वाक्यम् अंशुमतो नृपः यज्ञं निर्वर्तयामास यथा कल्पं यथा विधि स्वपुरं त्वगमः श्रीमान् इष्टयज्ञो महीपतिः गङ्गायाश्चागमे राजा निश्चयं नाध्यगच्छत त्वा निश्चयं राजा कालेन महता महान् त्रिंशद्वर्षसहस्राणि राज्यं कृत्वा दिवं गतः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे एकचत्वारिंशः सर्गः सम्पूर्णम्